श्रीशुक उवाच योऽन्त्यो रिपुञ्जयो नाम भविष्यो बारुहद्रथः तस्यामात्यस्तु मुनिको हत्वा स्वामिनमात्मजम् प्रद्योतसंज्ञं राजानं कर्ता यत्पालकः सुतः विशाखयूपस्तत्पुत्रो भविता चाजकस्ततः नन्दिवर्धस्तु तत्पुत्रः पञ्चप्रद्योतना इमे अष्टत्रिंशोत्तरशतं भोक्ष्यन्ति पृथिवीमिमाम् शिशुनागस्ततो भाव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मा तस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विधिसारः सुतस्तस्या जातशत्रुर्भविष्यति दर्भकस्तत्सुतो भाव्यो दर्भकस्याजयस्ततः नन्दिवर्धन आजेयो महानन्दिश्च तत्सुतः शैशुनागादशैते वैषष्ट्युत्तरशतत्रयम् समाभोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठकलौ नृपाः महानन्दिसुतो राजन् शूद्रागर्भोद्भवो बली महापद्मापतिः कश्चित् कुलक्षत्रविनाशकृत् ततो नृपा भविष्यन्ति शूद्रप्राया अधार्मिकाः स एकच्छत्रां पृथिवीमनुल्लङ्घितशासनः शासिष्यति महापद्मो द्वितीय इव भार्गवः तस्य चाष्टौ भविष्यन्ति सुमालिप्रमुखाः सुताः य इमां पृथिवीं राजन् भोक्ष्यन्ति स्म शतं समाः नवनन्दान् द्विजः कश्चित् प्रपन्नानुद्धरिष्यति तेषामभावे जगतीं मौर्या भोक्ष्यन्ति वै कलौ स एव चन्द्रगुप्तं वै द्विजो राज्येऽभिषेक्ष्यति तत्सुतो वारिराजस्तु ततश्चाशोकवर्धनः सुयशा भविता यस्य संगतः सुयशः सुतः शालिशूकस्ततस्तस्य सोमशर्मा भविष्यति शतधन्वा ततस्तस्य भविता तु बृहद्रथः मौर्या ह्येते नवनृपाः सप्तत्रिंशच्छतोत्तरम् समाभोक्ष्यन्ति पृथिवीं कलौ कुरुकुलोद्वः हत्वा बृहद्रथं मौर्यं तस्य सेनापतिः कलौ पुष्पमित्रस्तु शुङ्गाह्वः स्वयं राज्यं करिष्यति अग्निमित्रस्ततस्तस्मात् सुज्येष्ठो भविता ततः वसुमित्रो भद्रकश्च पुलिन्दो भविता ततः ततो घोषः सुतस्तस्माद्वज्रमित्रो भविष्यति ततो भागवतस्तस्माद्देवहूतिः कुरुद्वः शुङ्गादशैते भोक्ष्यन्ति भूमिं वर्षशताधिकम् ततः कण्वानियं भूमिर्यास्यत्यल्पगुणान् नृपान् शुङ्गं हत्वा देवहूतिं कण्वो मात्यस्तु कामिनम् स्वयं करिष्यते राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रस्ततो नारायणः सुतः सुशर्माख्योऽस्य नृपतिः कण्वानां भविता ततः काण्वायना इमे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि भोक्ष्यन्ति वर्षाणां च कलौ युगे हत्वा कण्वं सुशर्माणं तद्भृत्यो वृषलो बली गां भोक्ष्यत्यान्ध्रजातीयः कञ्चित् कालमसत्तमः कृष्णनामा च तद्भ्राता भविता पृथिवीपतिः श्रीशान्तकर्णस्तत्पुत्रः पौर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुत्रस्तस्माच्छिबिलको नृप मेघस्वातिः शिबिलकाद्दृढमानस्तु तस्य च अनिष्टकर्मा हालेयस्तलङ्कस्तस्य चात्मजः पुरीषसेरुस्तत्पुत्रस्ततो राजा सुनन्दनः चकोरो दृढकायोऽस्य शिवख्यातिररिन्दमः तस्यापि गोमतीपुत्रः पुरीमान् भविता ततः शिवशिराः शिवस्कन्दो जयश्रीस्तत्सुतस्ततः विजयस्तत्सुतो भाव्यश्चन्द्रबीजः सुलोमधीः एते त्रिंशन्नृपतयश्चत्वार्यष्टशतानि च
षट्पञ्चाशच्च पृथिवीं भोक्ष्यन्ति कुरु नन्दन सप्ताभीरा आन्ध्रभृत्या दशगर्दभिनो नृपाः कङ्काः षोडश भूपाला भविष्यन्त्यतिलोलुपाः ततोऽष्टौ यवना भाव्याश्चतुर्दश तुरुष्कराः त्रयोदश सुरुण्डाश्च मौना एकादशैव तु एते भोक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवाधिकाञ्च नवतिं मौना एकादशक्षितिम् भोक्ष्यन्त्यब्दशतान्यङ्गत्रीणि वै संस्थिते कुले किल किलायान् नृपतयो भूतवंशोपवङ्गरैः शिशुनन्दिश्च तद्भ्राता यशोनन्दिः प्रवीरकः युक्ता एते वर्षशतं भविष्यन्त्यधिकानि षट् तेषां त्रयोदशसुता भवितारोऽथ बाह्लिकाः पुष्पमित्रोऽथ राजन्यो दुर्मित्रोऽस्य तथैव च एककाला इमे भूपाः सप्तान्ध्राः सप्तकोसलाः वैदूरपतयो भाव्या नैषधास्तत एव हि नैषधानां तु भविता विश्वस्फूर्जिः पुरञ्जयः करिष्यत्यवरान् वर्णान् पुलिन्दयदुमद्रकान् प्रजाश्च ब्रह्मभूयिष्ठाः स्थापयिष्यति दुर्मतिः वीर्यवान् क्षत्रमुत्साद्य पद्मवत्यां स वै पुरी अनुगङ्गमाप्रयागं गुप्तां भोक्ष्यति मेदिनीम् सौराष्ट्रावन्त्याभीराश्च शूद्राश्चार्बुदमालवाः व्रात्या द्विजा भविष्यन्ति शूद्रप्राया जनाधिपाः सिन्धोस्तटं चन्द्रभागां काञ्चीं काश्मीरमण्डलम् भोक्ष्यन्ति शूद्राव्रात्याश्चम्लेच्छा अब्रह्मवर्चसः तुल्यकाला इमे राजन्म्लेच्छप्रायाश्च भूभृतः एते धर्मा नृतपराः फल्गुदास्तीव्रमन्यवः स्त्रीबालगोद्विजघ्नाश्च परदारधनादृताः उदितास्तमितप्रायाः अल्पसत्त्वाल्पकायुषः असंस्कृताः क्रियाहीना रजसा तमसा वृताः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदास्तच्छीलाचारवादिनः श्रीशुक उवाच ततश्चानुदिनं धर्मः सत्यं शौचं क्षमादया कालेन बलिना राजन्नङ्क्ष्यन्त्यायुर्बलं स्मृतिः वित्तमेव कलौ नॄणां जन्माचारगुणोदयाः धर्मन्यायव्यवस्थायां कारणं बलमेव हि दाम्पत्येऽभिरुचिर्हेतुर्मायैव व्यावहारिके स्त्रीत्वे पुंस्त्वे चातिरतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमख्यातावन्योन्यापत्तिकारणम् आवृत्यन्यायदौर्बल्ये पाण्डित्ये चापलं वचः अनाढ्यतैवा साधुत्वे साधुत्वे दम्भ एव तु स्वीकार एव चोद्वाहे स्नानमेव प्रसाधनम् दूरे वार्यटनं तीर्थं लावण्ये केशधारणम् उदरं भरता स्वार्थः सत्यत्वे धार्ष्ट्यमेव हि दाक्ष्यं कुटुम्बभरणे यशोर्थं धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिराकीर्णे क्षितिमण्डले ब्रह्मविक्षत्रशूद्राणां यो बली भविता नृपः प्रजा हि लुब्धैराजन्यैर्निर्घृणैर्दस्युधर्मभिः आच्छिन्नदारद्रविणा यास्यन्ति गिरिकाननम् शाकमूलामिषक्षौद्रफलपुष्पादिभोजनाः अनावृष्ट्या विनङ्क्ष्यन्ति दुर्भिक्षाकरपीडिताः शीतवातातपप्रावृद्धिमैरन्योन्यतः प्रजाः क्षुत्रुषा व्याधिभिश्चैव सन्तप्यन्ते च चिन्तया 30-20 वर्षाणि परमायुः कलौ नृणाम् क्षीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतान् धर्मे नष्टे वेदपथे नृणाम्
पाखण्डप्रचुरे धर्मे दस्युप्रायेषु राजसु चौर्यानृतवृथा हिंसा नानावृत्तिषु वै नृषु शूद्रप्रायेषु वर्णेषु छागप्रायासु धेनुषु गृहप्रायेष्वाश्रमेषु योनिप्रायेषु बन्धुषु अणुप्रायेष्वौषधीषु शमिप्रायेषु स्थास्नुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलौ गतप्राये जनेषु परधर्मसु धर्मत्राणाय सत्त्वेन भगवानवतरिष्यति चराचरगुरोर्विष्णोरीश्वरस्याखिलात्मनः धर्मत्राणाय साधूनां जन्मकर्मापनुत्तये शम्बलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशसः कल्किः प्रादुर्भविष्यति अश्वमाशुगमारुह्य देवदत्तं जगत्पतिः असिना साधुदमनमष्टैश्वर्यगुणान्वितः विचरन्नसिमान् क्षोण्यां हयेना प्रतिमद्युतिः नृपलिङ्गच्छदो दस्यून् कोटिशो निहनिष्यति अथ तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेवाङ्गरागातिपुण्यगन्धानिलस्पृशाम् पौरजानपदानां वैहतेष्वखिलदस्युषु तेषां प्रजाविसर्गश्च स्थविष्ठः सम्भविष्यति वासुदेवे भगवति सत्त्वमूर्तौ हृदि स्थिते यदावतीर्णो भगवान् कल्की धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजासूतिश्च सात्विकी यदा चन्द्रश्च सूर्यश्च तथातिष्ये बृहस्पतिः एकराशौ समेष्यन्ति तदा भवति तत्कृतम् येतीता वर्तमाना ये भविष्यन्ति पार्थिवाः ते त उद्देशतः प्रोक्ता वंशजाः सूर्यसोमयोः आरभ्य भवतो जन्म यावन्नन्दाभिषेचनम् एतद्वर्षसहस्रं तु 115 सप्तर्षीणां तु यौ पूर्वौ दृश्येते उदितौ दिवि तयोस्तु मध्ये नक्षत्रं दृश्यते यत्समन्निशि तेनैते ऋषयो युक्तास्तिष्ठन्त्यब्दशतं नृणाम् ते त्वदीये द्विजाः काले अधुना चाश्रिता मघाम् विष्णोर्भगवतो भागः कृष्णाख्योऽसौ दिवङ्गतः तदा विशत्कलिर्लोकं पापे यद्रमते जनः यावत्सपादपद्माभ्यां स्पृशन्नास्ते रमापतिः तावत्कलिर्वै पृथिवीं पराक्रान्तुं न चाशकत् यदा देवर्षयः सप्तमघासु विचरन्ति तदा प्रवृत्तस्तु कलिर्द्वादशाब्दशतात्मकः यदा मघाभ्यो यास्यन्ति पूर्वाषाढां महर्षयः तदानन्दात् प्रभृत्येष कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातस्तस्मिन्नेव तदाहनि प्रतिपन्नं कलियुगमिति प्राहुः पुराविदः दिव्याब्दानां सहस्रे तु प्रतियाते पुनः कृतम् भविष्यति यदा नॄणां मन आत्मप्रकाशकम् इत्येवं मानवो वंशो यथा संख्यायते भुवि तथा विट्शूद्रविप्राणां वंशाज्ञेया युगे युगे एतेषां नामलिङ्गानां पुरुषाणां महात्मनां कथामात्रावशिष्टानां कीर्तिरेव स्थिता भुवि देवापिष्यन्तनोर्भ्राता मनुश्चेक्ष्वाकुवंशजः कलापग्राम आसाते महायोगबलान्वितौ ताविहैत्यकलेरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववत् प्रथयिष्यतः कृतं त्रेताद्वापरं च कलिश्चेति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन्नेते मया प्रोक्ता नरदेवास्तथा परे भूमौ ममत्वं कृत्वान्ते हि त्वे मान्निधनं गताः
कृमिविड्भस्मसंज्ञान्ते राजनाम्नोऽपि यस्य च भूतध्रुं मनुते स्वार्थं किं वेद निरयो यतः कथं सेयमखण्डा भूः पूर्वैर्मत्पुरुषैर्धृता मत्पुत्रस्य च पौत्रस्य मत्पूर्वावंशजस्य च तेजोबन्नात्मकं कायं गृहीत्वात्मतया मुधा महीं ममतया चोभौ हित्वान्ते दर्शनं गताः ये ये भूपतयो राजन् भुञ्जते भुवमोजसा कालेन ते कृताः सर्वे कथामात्राः कथासु वै। श्रीशुक उवाच दृष्ट्वात्मनिर्जयव्यग्रान् नृपान् हसति भूरियम् अहो मां विजिगीषन्ति मृत्योः क्रीडनका नृपाः कामयेष नरेन्द्राणां मोघः स्याद्विदुषामपि येन फेनोपमे पिण्डे येन विस्रम्भिता नृपाः पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रिणः ततः सचिवपौराप्तकरीन्द्रानथ कण्टकान् एवं क्रमेण जेष्यामः पृथ्वीं सागरमेखलाम् इत्याशाबद्धहृदया न पश्यन्त्यन्तिकेऽन्तकम् समुद्रावरणान् जित्वा मां विशन्त्यब्धिमोजसा कियदात्मजयस्यैतन्मुक्तिरात्मजये फलम् यां विसृज्यैव मनवस्तत्सुताश्च कुरुद्वः गता यथागतं युद्धे तां मां जेष्यन्त्यबुद्धयः मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते ह्यसतां राज्ये ममता बद्धचेतसाम् ममैवेयं महीकृत्स्ना न ते मूढेति वादिनः स्पर्धमाना मिथो घ्नन्ति म्रियन्ते मत्कृते नृपाः पृथुः पुरूरवागाधिर्भरतो नहुषोऽर्जुनः मान्धाता सगरो रामः खट्वाङ्गो धुन्धुहा रघुः तृणबिन्दुर्ययातिश्च शर्यातिः शन्तनुर्गयः भगीरथः कुवलयाश्वः ककुत्स्थो नेषधो नृगः हिरण्यकशिपुर्वृत्रो रावणो लोकरावणः नमुचिः शम्बरो भौमो हिरण्याक्षोऽथ तारकः अन्ये च बहवो दैत्या राजानो ये प्रजेश्वराः सर्वे सर्वविदः शूराः सर्वे सर्वजितो जिताः ममतां मय्यमर्त्यायां कृत्वोच्चैर्मत्यधर्मिणः कथावशेषाः कालेन ह्यकृतार्थाः कृता अहो कथा इमास्ते कथिता महीयसां विताय लोकेषु यशः परेयुषाम् विज्ञानवैराग्यविवक्षया विभो वचो विभूतिर्न तु पारमार्थ्यम् यत्रोत्तमश्लोकगुणानुवादः सङ्गीयते भीक्ष्णममङ्गलघ्नः तमेव नित्यं शृणुतादभीक्ष्णं कृष्णे मलां भक्तिमभीप्समानः राजोवाच केनोपायेन भगवन् कलेर्दोषान् कलौ जनाः विधमिष्यन्त्युपचितांस्तन्मे ब्रूहि यथा मुने युगानि युगमानं च मानं प्रलयकल्पयोः कालस्येश्वररूपस्य गतिं विष्णोर्महात्मनः श्रीशुक उवाच कृते प्रवर्तते धर्मश्चतुष्पात्तज्जनैर्धृतः सत्यं दया तपो दानमिति पादा विभोर्नृप सन्तुष्टाः करुणामैत्राः शान्ता दान्तास्तितिक्षवः आत्मा रामाः समदृशः प्राय आश्रमिणो जनाः त्रैतायान् धर्मपादानां तुर्यांशो हीयते शनैः अधर्मपादैरनृतहिंसा सन्तोषविग्रहैः तदा क्रियातपोनिष्ठा नातिहिंसा न लम्पटाः त्रैवर्गिकास्त्रयी वृद्धा वर्णा ब्रह्मोत्तरा नृपाः तपः सत्यदयादानेष्वर्धं ह्रसति द्वापरे हिंसा तुष्ट्यनृतद्वैधैर्धर्मस्याधर्मलक्षणैः यशस्विनो महाशालाः स्वाध्यायाध्ययने रताः आढ्याः कुटुम्बिनो दृष्टावर्णाः क्षत्रद्विजोत्तमाः
कलौ तु धर्महेतूनां पर्यासो धर्महेतुभिः एधमानैः क्षीयमाणो ह्यन्ते सोऽपि विनश्यति तस्मिन् लुब्धा दुराचारा निर्दयाः शुष्कवैरिणः दुर्भगा भूरिदर्पाश्च शूद्रदासोत्तराः प्रजाः सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसञ्चोदितास्ते वै परिवर्तन्त आत्मनि प्रसीदति यदा सत्त्वं मनो बुद्धीन्द्रियाणि च तदा कृतयुगं विद्याज्ञाने तपसि यद्रुचिः यदा कर्मसु कामेषु भक्तिर्यशसि देहिनां तदा त्रेता रजो वृत्तिरिति जानीत बुद्धिमान् यदा लोभस्त्वसन्तोषो मानो दम्भोऽथ मत्सरः कर्मणां चापि काम्यानां द्वापरं तद्रजस्तमः यदा मायानृतं तन्द्री निद्रा हिंसा विषादनम् शोको मोहो भयं दैन्यं सकलिस्तामसः स्मृतः यस्मात् क्षुद्रदृशो मर्त्याः क्षुद्रभाग्या महाशनाः कामिनो वृत्तिहीनाश्च स्वैरिण्यश्च स्त्रियो सतीः दस्योत्कृष्टा जनपदा वेदाः पाखण्डदूषिताः राजानश्च प्रजाभक्ष्याः शिष्णोदरपरा द्विजाः अव्रता वटवो शौचा भिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामवासान्यासिनोत्यर्थलोलुपाः ह्रस्वकाया महाहारा भूर्यपत्या गतह्रियः शश्वत्कटुकभाषिण्यश्चौर्यमायोरुसाहसाः पणयिष्यन्ति वै क्षुद्राः किराटान् कूटकारिणः अनापद्यपि मंस्यन्ते वार्तां साधुजुगुप्सिताम् पतिं त्यक्ष्यन्ति निर्द्रव्यं भूत्या अप्यखिलोत्तमम् भृत्यं विपन्नं पतयः कौलङ्गाश्चापयस्विनीः पितॄन् भ्रातॄन् स्वश्रूर्ज्ञातीन् हत्वा सौरतसौहृदाः श्वशुरश्यालसंवादा दीनास्त्रैणा कलौ नराः शूद्राः प्रतिग्रहीष्यन्ति तपोवेशोपजीविनः धर्मं वक्ष्यन्त्यधर्मज्ञा अधिरुह्योत्तमासनम् नित्यमुद्विग्नमनसो दुर्भिक्षकरकर्षिताः निरन्ने भूतले राजन्ननावृष्टिभयातुराः वासोन्नपानशयनव्यवायस्नानभूषणैः हीनाः पिशाचसन्दर्शा भविष्यन्ति कलौ प्रजाः कलौ काकणिकेऽप्यर्थे विगृह्य त्यक्तसौहृदाः त्यक्ष्यन्ति हि प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजास्थविरौ पितरावपि पुत्रीं भार्यां च कुलजां क्षुद्राः शिष्णोदरम्भराः कलौ न राजन् जगतां परं गुरुं त्रिलोकनाथानतपादपङ्कजम् प्रायेण मर्त्या भगवन्तमच्युतं यक्ष्यन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाण आतुरः पतन् स्खलन् वा विवशो गृणन् पुमान् विमुक्तकर्मार्गल उत्तमां गतिं प्राप्नोति यक्ष्यन्ति नतं कलौ जनाः पुंसां कलिकृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वं हरति चित्तस्थो भगवान् पुरुषोत्तमः श्रुतः संकीर्तितोऽध्यातः पूजितश्चादृतोऽपि वा नृणान् धुनोति भगवान् हृत्स्थो जन्मायुताशुभम् यथा हेम्निस्थितो वह्निर्दुर्वर्णं हन्ति धातुजम् एवमात्मगतो विष्णुर्योगिनामशुभाशयम् विद्यातपः प्राणनिरोधमैत्रीतीर्थाभिषेकं व्रतदानजप्यैः नात्यन्तशुद्धिं लभतेऽन्तरात्मा यथा हृदि स्थे भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदि स्थं कुरु केशवम् म्रियमाणो ह्यवहितस्ततो यासि पराङ्गतिम् म्रियमाणैरभिध्येयो भगवान् परमेश्वरः आत्मभावन्नयत्यङ्ग सर्वात्मा सर्वसम्भवः
कलेर्दोषनिधे राजन्नस्ति ह्येको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते यध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायाः कलौ तद्धरिकीर्तनात्। श्रीशुक उवाच कालस्ते परमाण्वादिर्द्विपरार्धावधिर्नृप कथितो युगमानञ्च शृणु कल्पलयावथ चतुर्युगसहस्रं तु ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवश्चतुर्दशविशाम्पते यदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे यत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् ह्येतेनन्तासनो विश्वमात्मसात्कृत्य आत्मभूः द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्ठिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्घातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्नेह्यन्योन्यं भक्ष्यमाणाः क्षुधार्दिताः क्षयं यास्यन्ति शनकैः कालेनोपद्रुताः प्रजाः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः रश्मिभिः पिबते घोरैः सर्वन्नैव विमुञ्चति ततः सांवर्तको वह्निः सङ्कर्षणमुखोत्थितः दहत्यनिलवेगोत्थः शून्यान् भूविवरानथ उपर्यधः समन्ताच्च शिखाभिर्वह्निः सूर्ययोः दह्यमानं विभात्यण्डं दग्धगोमयपिण्डवत् ततः प्रचण्डपवनो वर्षाणामधिकं शतम् परः सांवर्तको वाति धूम्रं खं रजसावृतम् ततो मेघकुलान्यङ्गचित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति नदन्तिरभसस्वनैः तदा भूमेर्गन्धगुणं ग्रसन्त्याप उपप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपां रसमथो तेजस्ता लीयन्तेऽथ नीरसाः ग्रसते तेजसो रूपं वायुस्तद्रहितं तदा लीयते चानिले तेजो वायोः खं ग्रसते गुणम् स वै विशति खं राजंस्ततश्च नभसो गुणम् शब्दं ग्रसति भूतादिर्नभस्तदनुलीयते महान् ग्रसत्यहङ्कारं गुणाः सत्त्वादयश्च तम् ग्रसते व्याकृतं बीजं गुणान् कालेन चोदितम् न तस्य कालावयवैः परिणामादयो गुणाः अनाद्यनन्तमव्यक्तं नित्यं कारणमव्ययम् न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयोऽमि न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नजाग्रन्न च तत्सुषुप्तं न खञ्जलं भूरनिलोऽग्निरर्कः सुषुप्तवच्छून्यवदप्रतर्क्यं तन्मूलभूतं पदमामनन्ति लयः प्राकृतिको ह्येष पुरुषाव्यक्तयोर्यदा शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुताः बुद्धीन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयम् अन्वयव्यतिरेकाभ्यामाद्यन्तवदवस्तु यत् दीपश्चक्षुश्च रूपं च तेजसो न पृथक् भवेत् एवं धीः खानि मात्राश्च न स्युरप्युतमारुतात् बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति होच्यते मायामात्रमिदं राजन्नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तदा विश्वमुपयात्युदयाप्ययम् एते ह्यवयवाः प्रोक्ताः सर्वावयविनामिह विनार्थे न प्रतीयेरन् पटस्येवाङ्गतन्तवः
यत्सामान्यविशेषाभ्यामुपलभ्येत स भ्रमः अन्योन्यापाश्रयात् सर्वमाद्यन्तवदवस्तु च विकारः ख्यायमानोऽपि प्रत्यगात्मानमन्तरा न निरूप्यो ह्यणुरपि स्याच्चेत् स भ्रम आत्मनः न हि सत्यस्य नानात्वमविद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद्वज्ज्योतिषोर्वा तयोरपि यथा हिरण्यं बहुधा समीयते नृभिः क्रियाभिर्व्यवहारवर्त्मसु एवं वचोभिर्भगवानधोक्षजो व्याख्यायते वैदिकलौकिकैर्जनैः यथा घनोर्कप्रभवोर्कदर्शितो ह्यर्कांशभूतस्य च चक्षुषस्तमः एवं त्वहं ब्रह्मगुणस्तदीक्षितो ब्रह्मांशकस्यात्मन आत्मबन्धनः घनो यदार्कप्रभया विदीर्यते चक्षुस्वरूपं परमीक्षते तदा यदा ह्यहङ्कार उपाधिरात्मनो जिज्ञासया नश्यति तर्ह्यनुस्मरेत् यदैवमेतेन विवेकहेतिना मायामयाहङ्करणात्मबन्धनम् छित्त्वाच्युतात्मानुभवोऽवतिष्ठते तमाहुरात्यन्तिकमङ्गसम्प्लवम् नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्तिप्रलयावेके सूक्ष्मज्ञाः सम्प्रचक्षते कालस्रोतो जवेनाशु ह्रियमाणस्य नित्यदा परिमाणाद्यवस्थास्ता जन्मप्रलयहेतवः अनाद्यन्तवतानेन कालेनेश्वरमूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकश्चैव तथा प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एताः कुरुश्रेष्ठजगद्विधातुर्नारायणस्याखिलसत्त्वधाम्नः लीलाकथास्ते कथिताः समासतः कार्त्स्न्येन नाजोऽप्यभिधातुमीशः संसारसिन्धुमतिदुस्तरमुत्तितीर्षोर्नान्यः प्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसनिषेवणमन्तरेण पुंसो भवेद्विविधदुःखदवार्दितस्य पुराणसंहितामेतां ऋषिर्नारायणो व्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंहिताम् एतां वक्ष्यत्यसौ सूतऋषिभ्यो निमिषालये दीर्घसत्रे कुरुश्रेष्ठसम्पृष्टः शौनकादिभिः अत्रानुवर्ण्यते भीक्ष्णं विश्वात्मा भगवान् हरिः यस्य प्रसादजो ब्रह्मा रुद्रः क्रोधसमुद्भवः त्वञ्च राजन्मरिष्येति पशुबुद्धिमिमां जहि न जातः प्रागभूतोऽद्य देहवत्त्वन्न नङ्क्ष्यसि न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान् बीजाङ्कुरवद्देहादेर्व्यतिरिक्तो यथा नलः स्वप्ने यथा शिरश्छेदः पञ्चत्वाद्यात्मनस्तथा यस्मात् पश्यसि देहस्य तत आत्मा ह्यजोमरः घटे भिन्ने यथाकाश आकाशस्याद्यथा पुरा एवं देहे मृते जीवो ब्रह्म सम्पद्यते पुनः मनःसृजति वै देहान् गुणान् कर्माणि चात्मनः तन्मनःसृजते माया ततो जीवस्य संसृतिः स्नेहाधिष्ठानवर्त्यग्निसंयोगो यावदीयते तावद्दीपस्य दीपत्वमेवं देहकृतो भवः रजःसत्त्वतमो वृत्त्या जायेतैधेत नश्यति न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्तयोः परः आकाशवद्ध्रुवाधारो ध्रुवो नानामितस्ततः एवमात्मानमात्मस्थमात्मनैवामृषप्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन न त्वां धक्ष्यति तक्षकः मृत्यवो नोपसर्पन्ति मृत्यूनां मृत्युमीश्वरम्
अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्ष्य चात्मानमात्मन्याधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विषाननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथा त्वं पृष्टवान् नृप हरेर्विश्वात्मनश्चेष्टां किं भूयः श्रोतुमिच्छसि सूत उवाच एतन्निशम्य मुनिनाभिहितं परीक्षिद्व्यासात्मजेन निखिलात्मदृशा समेन तत्पादपद्ममुपसृत्य न तेन मूर्ध्ना बद्धाञ्जलिस्तमिदमाह स विष्णुरातः परीक्षिदुवाच सिद्धोऽस्म्यनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षादनादिनिधनो हरिः नात्यद्भुतमिदं मन्ये महतामच्युतात्मनां दीनेषु तापतप्तेषु भूतेषु यदनुग्रहः पुराणसंहितामेतामश्रौषं भवतो ह्यहं यस्यां खलूत्तमश्लोको भगवाननुवर्ण्यते भगवंस्तक्षकादिभ्यो मृत्युभ्यो न बिभेम्यहं प्रविष्टो ब्रह्मनिर्वाणमभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मन् वाचं यच्छाम्यधोक्षजे मुक्तकामाशयं चेतः प्रवेक्ष्ये विसृजाम्यसून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदम् सूत उवाच इत्युक्तस्तमनुज्ञाय भगवान् बादरायणिः जगामभिक्षुभिः साकं नरदेवेन पूजितः परीक्षिदपि राजर्षिरात्मन्यात्मानमात्मना समाधाय परं दध्यावस्पन्दासुर्यथा तरुः प्राक्कूले बर्हिष्यासीनो गङ्गाकूल उदङ्मुखः ब्रह्मभूतो महायोगी निस्सङ्गश्छिन्नसंशयः तक्षकः प्रहितो विप्राः क्रुद्धेन द्विजसूनुना हन्तुकामो नृपं गच्छन् ददर्श पथि काश्यपम् तन्तर्पयित्वा द्रविणैर्निवर्त्य विषहारिणम् द्विजरूपप्रतिच्छन्नः कामरूपो दशन् नृपम् ब्रह्मभूतस्य राजर्षेर्देहो हि गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनाम् हाहाकारो महानासीद् भुवि खेदिक्षु सर्वतः विस्मिता अभवन् सर्वे देवासुरनरादयः देवदुन्दुभयोने दुर्गन्धर्वाप्सरसो जगुः ववृषुः पुष्पवर्षाणि विबुधाः साधुवादिनः जनमेजयस्वपितरं श्रुत्वा तक्षकभक्षितम् अथाजुहाव संक्रुद्धः सर्पान् सत्रे सह द्विजैः सर्पसत्रे समिद्धेऽग्नौ दह्यमानान् महोरगान् दृष्ट्वेन्द्रं भयसंविघ्नस्तक्षकः शरणं ययौ नापश्यत्तक्षकं तत्र राजा पारीक्षितो द्विजान् उवाच तक्षकः कस्मान्न दह्येतोरगाधमः तङ्गोपायति राजेन्द्र इन्द्रः शरणमागतम् तेन संस्तम्भितः सर्पस्तस्मान्नाग्नौ पतत्यसौ पारीक्षित इति श्रुत्वा प्राहर्त्विज उदारधीः सहेन्द्रस्तक्षको विप्रानाग्नौ किमिति पात्यते तच्छ्रुत्वा जुहुवुर्विप्राः सहेन्द्रं तक्षकं मखे तक्षकाशु पतस्वेह सहेन्द्रेण मरुत्वता इति ब्रह्मोदिताक्षेपैस्थानादिन्द्रः प्रचालितः बभूव सम्भ्रान्तमतिः स विमानः स तक्षकः तं पतन्तं विमानेन सह तक्षकमम्बरात् विलोक्याङ्गिरसः प्राह राजानन्तं बृहस्पतिः नैष त्वया मनुष्येन्द्रवधमर्हति सर्पराट् अनेन पीतमं मृतमथायमजरामरः जीवितं मरणं जन्तोर्गतिस्वेनैव कर्मणा
राजंस्तेन विना नान्यो प्रदाता सुखदुःखयोः सर्पचोरादिवह्निं बुक्षुतृड्व्याध्यादिभिर्नृप पञ्चत्वमृच्छते जन्तुर्भुङ्क्त आरब्धकर्म च तस्मात् सत्रमिदं राजन् संस्थीयेताभिचारिकम् सर्पा अनागसो दग्धा जनैर्दिष्टं हि भुज्यते इत्युक्तः स तथेत्याह महर्षेर्मानयन् वचः सर्पसत्रादुपरतः पूजयामास वाक्पतिम् सैषा विष्णोर्महामाया बाध्यबाधकलक्षणा यया मुह्यत्यसावात्मा भूतेषु गुणवृत्तिभिः न यत्र दुर्भाव्यतया विराजते मायात्मवादे सकृदात्मवादिभिः न यद्विवादो विविधस्तदाश्रयो मनश्च सङ्कल्पविकल्पवृत्तियत् न यत्र सृज्यं सृजतो भयोः परं श्रेयश्च जीवस्त्रिभिरन्वितः स्वयम् तदेतदुत्सादितबाध्यबाधकन्निषिध्य चोर्मीन् विरमेत तन्मुनिः परं पदं वैष्णवमामनन्ति यन्नेति नेतीत्यतदुत्सिसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदाहुदोपगुह्यावसितं समाहितैः तदेतदधिगच्छन्ति विष्णोर्यत्परमं पदम् अहं ममेति दौर्जन्यन्न येषां देहगेहजम् अतिवादांस्तितिक्षेतनावमंस्येत कञ्चन न चेमन्देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णायाकुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहितामध्यगामिमाम् शौनक उवाच पैलादिभिर्व्यासशिष्यैर्वेदाचार्यैर्महात्मभिः वेदा वै कतिधा व्यस्ता एतत् सौम्याभिधेहिनः सूत उवाच समाहितात्मनो ब्रह्मन् ब्रह्मणः परमेष्ठिनः हृदाकाशादभून्नादो वृत्तिरोधाद्विभाव्यते यदुपासनया ब्रह्मन् योगिनो मलमात्मनः द्रव्यक्रियाकारकाख्यं धूत्वा यान्त्यपुनर्भवम् ततो भूत्रिवृदोङ्कारो यो व्यक्तप्रभवस्वराट् यत्तल्लिङ्गं भगवतो ब्रह्मणः परमात्मनः शृणोति य इमं स्फोटं सुप्तः श्रोतेव शून्यदृक् येन वाग्व्यज्यते यस्य व्यक्तिराकाश आत्मनः स्वधाम्नो ब्रह्मणः साक्षाद्वाचकः परमात्मनः स सर्वमन्त्रोपनिषद्वेदबीजं सनातनम् तस्य संस्त्रयो वर्णा अकाराद्या भृगूद्वः धार्यन्ते यैस्त्रयो भावा गुणनामर्थवृत्तयः ततोऽक्षरसमाम्नायमसृजद्भगवानजः अन्तस्थोष्मस्वरस्पर्शह्रस्वदीर्घादिलक्षणम् तेनासौ चतुरो वेदांश्चतुर्भिर्वदनैर्विभुः सव्याहृतिकांसोङ्कारांश्चातुर्होत्र विवक्षया पुत्रानध्यापयत्तांस्तु महर्षीन् ब्रह्मकोविदान् ते तु धर्मोपदेष्टारः स्वपुत्रेभ्यः समादिशन् ते परम्परया प्राप्तास्तत्तच्छिष्यैर्धृतव्रतैः चतुर्युगेष्वथ व्यस्ता द्वापरादौ महर्षिभिः क्षीणायुषः क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यस्यन् हृदि स्थाच्युतनोदिताः अस्मिन्नप्यन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्यैर्लोकपालैर्याचितो धर्मगुप्तये पराशरात् सत्यवत्यामंशां शकलया विभुः अवतीर्णो महाभागवेदञ्चक्रे चतुर्विधम् ऋगथर्वयजुस्साम्नां राशीनुद्धृत्य वर्गशः चतस्रः संहिताश्चक्रे सूत्रैर्मणिगणानिव तासां स चतुरः शिष्यानुपहूय महामतिः एकैकां संहितां ब्रह्मन्नेकैकस्मै ददौ विभुः
पैलायसंहितामाद्यां बह्वृचाख्यामुवाचः वैशम्पायनसंज्ञाय निगदाख्यं यजुर्गुणम् साम्नाञ्जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गिरसान्नाम स्वशिष्याय सुमन्तवे पैलस्वसंहितामूचे इन्द्रप्रमितये मुनिः बाष्कलाय च सोऽप्याह शिष्येभ्यः संहितां स्वकाम् चतुर्धाव्यस्य बोध्याय याज्ञवल्क्याय भार्गव पराशरायाग्निमित्रे इन्द्रप्रमितिरात्मवान् अध्यापयत् संहितां स्वां माण्डूकेयमृषिङ्कविम् तस्य शिष्यो वेदमित्रः सौभर्यादिभ्य ऊचिवान् शाकल्यस्तत्सुतस्तान् तु पञ्चधाव्यस्य संहिताम् वाच्यमौद्गल्यशालीयगोसत्यशिशिरेष्वधात् जातूकर्ण्यश्च तच्छिष्यः सनिरुक्तां स्वसंहिताम् व्यलीकयोगपैलालविरजेभ्यो ददौ मुनिः बाष्कलिः प्रतिशाखाभ्यो बालखिल्याख्यसंहिताम् चक्रे बालाय निर्भज्य कासाराश्चैव तान् दधुः बह्वृचाः संहिताः ह्येता एभिर्ब्रह्मर्षिभिर्धृताः श्रुत्वैतच्छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायनशिष्या वै चरकाध्वर्यवो भवन् यच्चेरुर्ब्रह्महत्यां हक्षपणाय गुरोर्व्रतम् याज्ञवल्क्यस्तु तच्छिष्य आहांहो भगवन् कियत् चरितेनाल्पसाराणां चरिष्येऽहं सुदुष्करम् इत्युक्तो गुरुरप्याह कुपितो याह्यलन्त्वया विप्रावमन्त्रा शिष्येण मदधीतं त्यजाश्विति देवरातसुतः सोऽपि छर्दित्वा यजुषाङ्गणम् ततो गतोऽथ मुनयो ददृशुस्तान्यजुर्गणान् भूत्वा तित्तिरयो ब्रह्मन् तल्लोलुपतया ददुः तैत्तिरीया इति यजुःशाखा आसन् सुपेशलाः याज्ञवल्क्यस्ततो ब्रह्मन् छन्दांस्यधिगवेशयन् गुरोरविद्यमानानि सूपतस्थेऽर्कमीश्वरम् याज्ञवल्क्य उवाच ॐ नमो भगवते आदित्यायाखिलजगदात्मस्वरूपेण कालरूपेण च चतुर्विधभूतनिकायानाम् ब्रह्मादिस्तम्भपर्यन्तानामन्तर्हृदयेषु बहिरप्याकाश इवोपाधिना व्यवधीयमानो भगवानेक एव क्षणलवनिमेषाद्यवयवोपचित संवत्सरगणेन तोयादानविसर्गाभ्यामिमाम् लोकयात्रामनुवहति यदिह वाव विबुधर्षभ सवितरदस्तपत्यनुसवनमहरहराम् नाय विधिनोपतिष्ठमानानामखिलदुरितव्रजिनबीजावभर्जनम् भगवतः समभिधीमहि तपनमण्डलम् य इह वावस्थिरचरनिकराणां स्वनिकेतनानाम् मनैन्द्रियासुगणान् अनात्मनस्तत्त्वं स्वयमात्मान्तर्यामी प्रचोदयति य एवेमं लोकमतिकरालवदनान्धकारसंज्ञा जगरगृहीतम् मृतकमिव विचेतनमवलोक्यानुकम्पया परमकारुणिक ईक्षयैवोत्थाप्याहरहरनुसवनम् श्रेयसि स्वधर्माख्य आत्मावस्थाने प्रवर्तयत्यनिमिषाधिपतिरसाधूनाम् भयमुदीरयन्नटति परित आशापालैस्तत्र तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः अथः भगवंस्तव चरणनलिनयुगलम् त्रिभुवनगुरुभिरभिवन्दितमहमयातयामयजुःकाम उपसरामीति सूत उवाच एवं स्तुतः स भगवान् वाजिरूपधरो रविः यजूंषयातयामानि मुनयेदात्प्रसादितः यजुर्भिरकरोच्छाखा दशपञ्चसुतैर्विभुः जगहुर्वाजसन्न्यस्ताः काण्वमाध्यन्दिनादयः जैमिनेः सामगस्यासीत् सुमन्तुस्तनयो मुनेः
सुमन्वांस्तत्सुतस्ताभ्यामेकैकां प्राह संहिताम् सुकर्मा चापि तच्छिष्यः सामवेदतरोर्महान् सहस्रं संहिताभेदं चक्रे साम्नान्ततो द्विजः हिरण्यनाभः कौसल्यः पौष्यञ्जिश्च सुकर्मणः शिष्यौ जगृहतुश्चान्य आवन्त्यो ब्रह्मवित्तमः उदीच्याः सामगाः शिष्या आसन् पञ्चशतानि वै पौष्यञ्ज्यावन्त्ययोश्चापि तांश्चोदीच्यान् प्रचक्षते लौगाक्षिर्लाङ्गलिः कुल्यः कुसीदः कुक्षिरेव च पौष्यञ्जिशिष्या जगृहुः संहितास्ते शतं शतम् कृतो हिरण्यनाभस्य 24 शिष्य ऊचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् अथर्ववित्सुमन्तुश्च शिष्यमध्यापयत्स्वकाम् संहितां सोऽपि पथ्याय वेददर्शाय चोक्तवान् शौक्लायनिर्ब्रह्मवालिर्मोदोषः पिप्पलायनिः वेददर्शस्य शिष्यास्ते पथ्यशिष्यानथो शृणु कुमुदः शौनको ब्रह्मञ्जाजलिश्चाप्यथर्ववित् बभ्रुशिष्योऽप्यङ्गिरसः सैन्धवायन एव च अधीयेतां संहिते 2 सावर्ण्याद्यास्तथा परे नक्षत्रकल्पः शान्तिश्च कश्यपाङ्गिरसादयः एते आथर्वणाचार्याः शृणु पौराणिकान् मुने त्रय्यारुणिः कश्यपश्च सावर्णिरकृतव्रणः वैशम्पायनहारीतौ 6 वै पौराणिका इमे अधीयन्तव्यासशिष्यात् संहितां मत्पितुर्मुखात् एकैकामहमेतेषां शिष्यः सर्वां समध्यगाम् काश्यपोऽहञ्च सावर्णी रामशिष्यो कृतव्रणः अधीमहि व्यासपुत्राच्च तस्रो मूलसंहिताः पुराणलक्षणं ब्रह्मन् ब्रह्मर्षिभिर्निरूपितम् शृणुष्व बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गश्चैव विसर्गश्च वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः 10 पुराणं तद्विदो विदुः क्वचित् 5 ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभान्महतस्त्रिवृतोऽहमः भूतसूक्ष्मेन्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानामेतेषां वासनामयः विसर्गो यः समाहारो जीवो जीवश्चराचरः वृत्तिर्भूतानि भूतानां चरणामचराणि च कृतेशेन नृणां तत्र कामाच्चोदनयापि वा रक्षाच्युतावतारेह विश्वस्यानुयुगे युगे तिर्यं मर्त्यर्षिदेवेषु हन्यन्ते यैस्त्रयीद्विषः मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वराः ऋषयोंशावताराश्च हरेः 6 राज्ञां मनुप्रसूतानां वंशस्त्रैकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्च ये नैमित्तिकः प्राकृतिको नित्य आत्यन्तिको लयः संस्थेतिकविभिः प्रोक्ता चतुर्धास्य स्वभावतः हेतुर्जीवोऽस्य सर्गादेरविद्याकर्मकारकः यं वानुषायिनं प्राहुरव्याकृतमुता परे व्यतिरेकान्वयौ यस्य जाग्रत्स्वप्नसुषुप्तिषु मायामयासु तद्ब्रह्मजीववृत्तिष्वपाश्रयः पदार्थेषु यथा द्रव्यं तन्मात्रं रूपनामसु बीजादिपञ्चतान्तासु ह्यवस्थासु युतायुतम् विरमेत यदा चित्तं हित्वा वृत्तित्रयाश्रयम् योगेन वा तदात्मानं वेदनात्मा निवर्तते एवं लक्षणलक्ष्याणि पुराणानि पुराविदः मुनयोऽष्टादश प्राहुः क्षुल्लकानि महान्ति च
ब्राह्मं पाद्मं वैष्णवं च शैवं लिङ्गं च गारुडम् नारदीयं भागवतमाग्नेयं स्कन्दसञ्चितम् भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं सवामनम् वाराहं मात्स्यं कौर्म्यं च ब्रह्माण्डाख्यमिति त्रिषट् ब्रह्मणैतत्समाख्यातं शाखा प्रणयनं मुने शिष्यशिष्यप्रशिष्याणां ब्रह्मतेजोविदीपनम्। शौनक उवाच सूतजीवचिरं साधो वदनो वदतां वर तमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः आहुश्चिरायुषं ऋषिं मृकण्डुतनयं जनाः यः कल्पान्तेऽप्युर्वरितो येन ग्रस्तमिदं जगत् स वा अस्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते एक एवार्णवे भ्राम्यं ददर्श पुरुषं किल वटपत्रपुटे तोकं शयानन्त्वेकमद्भुतम् एष नः संशयो भूयाञ्जातः कौतूहलं यतः तन्नश्छिन्धि महायोगिन् पुराणेष्वपि सम्मतः। सूत उवाच प्रश्नस्त्वया महर्षेऽयं कृतो लोकभ्रमापहः नारायणकथा यत्र गीता कलिमलापहा प्राप्तद्विजातिसंस्कारो मार्कण्डेयः पितुः क्रमात् छन्दांस्यधीत्य धर्मेण तपस्वाध्यायसंयुतः बृहद्व्रतधरः शान्तो जटिलो वल्कलाम्बरः बिभ्रत्कमण्डलुन्दण्डमुपवीतं समेखलम् कृष्णाजिनं साक्षसूत्रं कुशांश्च नियमैर्युतः अग्न्यर्कगुरुविप्रांश्च स्वर्चयन् सन्ध्ययोर्हरिम् सायं प्रातः स गुरवे भैक्ष्यमाहृत्य वाग्यतः बुभुजे गुर्वनुज्ञातः सकृन्नो चेदुपोषितः एवं तपस्वाध्यायपरो वर्षाणामयुतायुतम् आराधयद्धृषीकेशं जिज्ञे मृत्युं सुदुर्जयम् ब्रह्मा भृगुर्भवो दक्षो ब्रह्मपुत्राश्च ये परे नृदेव पितृभूतानि तेनासन्नतिविस्मिताः इत्थं बृहद्व्रतधरस्तपस्वाध्यायसंयमैः दध्यावधोक्षजं योगाध्वस्तक्लेशोऽन्तरात्मना तस्यैवं युञ्जतश्चित्तं महायोगेन योगिनः व्यतीयाय महान् कालो मन्वन्तरषडात्मकः एतत्पुरन्दरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे तपोविशङ्कितो ब्रह्मन्नारेभे तद्विघातनम् गन्धर्वाप्सरसः कामं वसन्तं मलयानिलम् मुनये प्रेषयामास रजशस्तोभमदौ तथा ते वैतदाश्रमं जग्मुर्हिमाद्रेः पार्श्व उत्तरे पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो तत्राश्रमपदं पुण्यं पुण्यद्रुमलतान्वितं पुण्यद्विजकुलाकीर्णं पुण्यामलजलाशयम् मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितं मत्तबर्हिनटाटोपं मत्तद्विजकुलाकुलम् वायुः प्रविष्ट आदाय हिमनिर्झरसीकरान् सुमनोभिः परिष्वक्तो ववावुत्तं भयं स्मरम् उद्यच्चन्द्रनिशावक्त्रः प्रवालस्तबकालिभिः गायन्द्रुमलताजालैस्तत्रासीत् कुसुमाकरः अन्वीयमानो गन्धर्वैर्गीतवादित्रयूथपैः अदृश्यतात्तचापेषु स्वस्त्रीयूथपतिस्मरः हुत्वाग्निं समुपासीनं ददृशुः शक्रकिङ्कराः मीलिताक्षं दुराधर्षं मूर्तिमन्तमिवानलम् ननृतुस्तस्य पुरतस्त्रियोथो गायका जगुः मृदङ्गवीणापणवैर्वाद्यं चक्रुर्मनोरमम् सन्दधेस्त्रं स्वधनुषिकामः पञ्चमुखं तदा मधुर्मदो रजस्तोभ इन्द्रभृत्या व्यकम्पयन्
क्रीडन्त्याः पुञ्जकस्थल्याः कन्दुकैस्तनगौरवात् भृशमुद्विग्नमध्यायाः केशविभ्रंशितस्रजः इतस्ततो भ्रमदृष्टेश्चलन्त्या अनुकन्दुकम् वायुर्जहार तद्वासः सूक्ष्मं त्रुटितमेखलम् विससर्ज ततो बाणं मत्वा तं स्वजितं स्मरः सर्वं तत्राभवन्मोघमनीषस्य यथोद्यमः त इत्थमपकुर्वन्तो मुनेस्तत्तेजसा मुने दह्यमानानिववृतुः प्रबोध्याहिमिवार्भकाः इतीन्द्रानुचरैर्ब्रह्मन् धर्षितोऽपि महामुनिः यन्नागादहमो भावन्न तच्चित्रं महत्स्वपि दृष्ट्वा निस्तेजसं कामं सगणं भगवान् स्वराट् श्रुत्वानुभावं ब्रह्मर्षेर्विस्मयं समगात्परम् तस्यैवं युञ्जतश्चित्तं तपस्वाध्यायसंयमैः अनुग्रहायाविरासीन्नरनारायणो हरिः तौ शुक्लकृष्णौ नवकञ्जलोचनौ चतुर्भुजौ रौरववल्कलाम्बरौ पवित्रपाणी उपवीतकन्त्रिवृत्कमण्डलुन्दण्डमृजुं च वैणवम् पद्माक्षमालामुतजन्तुमार्जनं वेदं च साक्षात्तप एकरूपिणौ तपत्तडिद्वर्णपिशङ्गरोचिषा प्रांशूदधानौ विबुधर्षभार्चितौ ते वै भगवतो रूपे नरनारायणौ ऋषि वीक्ष्योत्थायादरेणोच्चैर्ननामाङ्गेन दण्डवत् एतत्सन्दर्शनानन्दनियतात्मेन्द्रियाशयः हृष्टरोमाश्रुपूर्णाक्षो न सेहेतावुदीक्षितुम् उत्थाय प्राञ्जलिः प्रह्व औत्सुक्यादाश्लिषन्निव नमो नम इतीशानौ बभाषे गद्गदाक्षरम् तयोरासनमादाय पादयोरवनिज्य च अर्हणेनानुलेपेन धूपमाल्यैरपूजयत् सुखमासनमासीनौ प्रसादाभिमुखौ मुनिः पुनरानम्य पादाभ्यां गरिष्ठाविदमब्रवीत् मार्कण्डेय उवाच किं वर्णये तव विभो यदुदीरितासुः संस्पन्दते तमनुवाङ्मनैन्द्रियाणि स्पन्दन्ति वै तनुभृतामजशर्वयोश्च स्वस्याप्यथापि भजतामनुभावबद्धः मूर्ति इमे भगवतो भगवंस्त्रिलोक्याः क्षेमाय तापविरमाय च मृत्युजित्यै नानाबिभर्ष्यनुपमान्यतनूर्यथेदं सृष्ट्वा पुनर्ग्रससि सर्वमिवोर्णनाभिः तस्यावितुस्थिरचरेशितुरङ्घ्रिमूलं यत्स्थन्न कर्मगुणकालरजस्पृशन्ति यद्वै स्तुवन्ति निनमन्ति यजन्त्यभीक्ष्णन् ध्यायन्ति वेदहृदया मुनयस्तदाप्त्यै नान्यत्तवाङ्घ्रुपनयादपवर्गमूर्ते क्षेमं जनस्य परितो भय ईश विद्मः ब्रह्मा बिभेत्यलमतो द्विपरार्धधिष्ण्यः कालस्य ते किमुत तत्कृतभौतिकानाम् तद्वै भजामृतधियस्तव पादमूलं हि त्वैतदात्मभिदमात्मगुरोः परस्य देहाद्यपार्थमसदित्यनभिज्ञमात्रं विन्देय चेत्तर्हि सर्वमनीषितार्थम् सत्वं रजस्तम इतीश तवात्मबन्धो मायामया स्थितिलयोदयहेतवोऽस्य लीलाधृता यदपि सत्त्वमयः प्रशान्त्यै नान्ये नृणां व्यसनमोहभियश्च याभ्याम् तस्मात्तवेह भगवन्नथ तावकानां शुक्लान् तनुं स्वदयितां कुशला भजन्ति यत्सात्वताः पुरुषरूपमुशन्ति सत्वं लोको यतो भयमुतात्मसुखं च नान्यत् तस्मै नमो भगवते पुरुषाय भूम्ने विश्वाय विश्वगुरवे परदेवतायै नारायणाय ऋषये च नरोत्तमाय हंसाय संयतगिरे निगमेश्वराय यं वै न वेदवितताक्षपथैर्भ्रमद्भिः सन्तं स्वखेष्वसुषु हृद्यपि दृक्पथेषु त्वन्मायया वृतमतिः सौयेव साक्षादाद्यस्तवाखिलगुरोरुपपद्यवेदम् यद्दर्शनन्निगम आत्मरहः प्रकाशं मुह्यन्ति यत्र कवयो जपरायतन्तः
तं सर्ववादविषयप्रतिरूपशीलं वन्दामहे पुरुषमात्मनिगूढबोधम्। सूत उवाच संस्तुतो भगवानित्थं मार्कण्डेयेन धीमता नारायणो नरसखः प्रीत आह भृगूद्वः। श्रीभगवानुवाच भो भो ब्रह्मर्षिवर्यासि सिद्ध आत्मसमाधिना मयि भक्त्या न पायिन्या तपस्वाध्यायसंयमैः वयन्ते परितुष्टास्मत्त्वद्बृहद्व्रतचर्यया वरं प्रतीच्छ भद्रन्ते वरदेशादभीप्सितम्। ऋषिरुवाच जितन्ते देवदेवेश प्रपन्नार्तिहराच्युत वरेणैतावतालन्नो यद्भवान् समदृश्यत वाञ्छन्त्यजादयो यस्य श्रीमत्पादाब्जदर्शनम् मनसा योगपक्वेन स भवान्मेक्षगोचरः। अथाप्यम्बुजपत्राक्षपुण्यश्लोकशिखामणे ईक्षेमायां ययालोकः सपालो वेदसद्भिदाम्। सूत उवाच इतीरितोर्चितः काममृषिणा भगवान्मुने तथेति सस्मयं प्रागाद्बदर्याश्रममीश्वरः तमेव चिन्तयन्नर्थमृषिः स्वाश्रम एव सः वसन्नग्न्यर्कसोमां बुभूवायुव्यदात्मसु ध्यायन् सर्वत्र च हरिं भावद्रव्यैरपूजयत् क्वचित्पूजां विसस्मारभक्तिप्रसरसम्प्लुतः तस्यैकदा भृगुश्रेष्ठपुष्पभद्रातटे मुने उपासीनस्य सन्ध्यायां ब्रह्मन् वायुरभून्महान् तञ्चण्डशब्दं समुदीरयन्तं बलाहका अन्वभवन् करालाः अक्षस्थविष्ठा मुमुचुस्तडिद्भिस्तन्वन्त उच्चैरभिवर्षधाराः ततो व्यदृश्यन्त चतुस्समुद्राः समन्ततः श्मातलमाग्रसन्तः समीरवेगोर्मिभिरुग्रनक्रभयानकावर्तगभीरघोषाः अन्तर्बहिश्चाद्भिरभिद्युभिर्घनैः शतह्रदाभिरुपतापितं जगत् चतुर्विधं वीक्ष्य महामना मुनिर्जलप्लुताङ्क्ष्मां विमनाः समत्रसत् तस्यैव मुद्वीक्षत ऊर्मिभीषणः प्रभञ्जनाघूर्णितवार्महार्णवः आपूर्यमाणः प्रवृषद्भिरम्बुदैक्ष्मामप्यधाद्वीपवर्षादिभिः समम् सक्ष्मान्तरिक्षं सदिवं सभागणं त्रैलोक्यमासीत् सहसाद्भिराप्लुतम् स एक एवोर्वरितो महामुनिर्बभ्राम विक्षिप्तजटो जडान्धवत् क्षुत्रुट्परीतो मकरैस्तिमिङ्गिलैरुपद्रुतो वीचिनभस्वता हृतः तमस्य पारे पतितो भ्रमद्दिशो न वेदखङ्गाञ्च परिश्रमोषितः क्वचिन्मग्नो महावर्ते तरलैस्ताडितः क्वचित् यादोभिर्भक्ष्यते क्वापि स्वयमन्योन्यघातिभिः क्वचिच्छोकं क्वचिन्मोहं क्वचिद्दुःखं सुखं भयम् क्वचिन्मृत्युमवाप्नोति व्याध्यादिभिरुपद्रुतः अयुतायुतवर्षाणां सहस्राणि शतानि च व्यतीयुर्भ्रमतस्तस्मिन् विष्णुमायावृतात्मनः स कदाचिद्भ्रमंस्तस्मिन् पृथिव्याः ककुदिद्विजः न्यग्रोधपोतं ददृशे फलपल्लवशोभितम् प्रागुत्तरस्यां शाखायां तस्यापि ददृशे शिशुम् शयानं पर्णपुटके ग्रसन्तं प्रभया तमः महामरकतः श्यामं श्रीमद्वदनपङ्कजम् कम्बुग्रीवं महोरस्कं सुनासं सुन्दरभ्रुवम् श्वासैजदलकव्रातमिश्रश्रीकर्णदाडिमम् विद्रुमाधरभासेषच्छोणायितसुधास्मितम् पद्मगर्भारुणापाङ्गं हृद्यहासावलोकनम् श्वासैजद्वलिसंविघ्ननिन्ननाभिचलोदरम् चार्वङ्गुलिभ्यां पाणिभ्यामुन्नीय चरणाम्बुजम् मुखे निधाय विप्रेन्द्रधयन्तं वीक्ष्य विस्मितः तद्दर्शनाद्वीतपरिश्रमो मुदा प्रोत्फुल्लः हृत्पद्मविलोचनाम्बुजः
प्रहृष्टरोमाद्भुतभावशङ्कितः प्रष्टुं पुरस्तं प्रससार बालकम्। तावच्छिशोर्वै श्वसितेन भार्गवः सोऽन्तः शरीरम् मशको यथा विशत्। तत्राप्यदोऽन्यस्तमचष्टकृत्स्नशो यथा पुरा मुह्यदतीव विस्मितः। खं रोदसी भगणानद्रिसागरान् द्वीपान् सवर्षान् ककुभस्सुरासुरान्। वनानि देशान् सरितः पुराकरान् खेटान् व्रजानाश्रमवर्णवृत्तयः। महान्ति भूतान्यथ भौतिकान्यसौ कालञ्च नानायुगकल्पकल्पनम्। यत्किञ्चिदन्यद्व्यवहारकारणं ददर्श विश्वं सदिवावभासितम्। हिमालयं पुष्पवहाञ्च तान्नदीन् निजाश्रमं यत्र ऋषि न पश्यत्। विश्वं विपश्यन् श्वसिताच्छिशोर्वै बहिर्निरस्तोऽन्यपतल्लयाब्धौ। तस्मिन् पृथिव्याः ककुतिप्ररूढं वटं च तत्पर्णपुटेशयानम्। तूकं च तत्प्रेमसुधास्मितेन निरीक्षितोपाङ्गनिरीक्षणेन। अथ तं बालकं वीक्ष्य नेत्राभ्यान्धिष्ठितं हृदि अभ्यगादति संहृष्टः परिष्वक्तुमधोक्षजम्। तावत् स भगवान् साक्षाद्योगाधीशो गुहाशयः अन्तर्दधे ऋषेः सद्यो यथेहानीशनिर्मिता। तमन्वथवटो ब्रह्मन् सलिलं लोकसम्प्लवम् तिरोधायिक्षणादस्य स्वाश्रमे पूर्ववत् स्थितः। सूत उवाच स एवमनुभूयेदन्नारायणविनिर्मितम् वैभवं योगमायायास्तमेव शरणं ययौ। ऋषिरुवाच प्रपन्नोऽस्म्यघ्रिमूलन्ते प्रपन्नाभयदं हरे। यन्माययापि विबुधा मुह्यन्त्यज्ञानकातराः। सूत उवाच तमित्थन्निभृतात्मानं वृषेण दिवि पर्यटन्। रुद्राण्या भगवान् रुद्रो ददर्श स्वगणैर्वृतः। अथो मा तं ऋषिं वीक्ष्य गिरिशं समभाषत। पश्येमं भगवन् विप्रन्निभृतात्मेन्द्रियाशयम्। निभृतो नन्वृषिव्रातस्तपापाये यथार्णवः। कुर्वस्य तपसः साक्षात् संसिद्धिं सिद्धिदो भवान्। श्रीमहादेव उवाच नैवेच्छत्याशिषः क्वापि ब्रह्मर्षिर्मोक्षमप्युत। भक्तिं परां भगवति लब्धवान् पुरुषे व्यये। अथापि संवदिष्यामो भवान्येतेन साधुना। अयं हि परमो लाभो नृणां साधुसमागमः। इत्युक्त्वा समुपेयाय भगवान् ससतां गतिः। ईशानः सर्वविद्यानामीश्वरः सर्वदेहिनां। तयोरागमनं साक्षादीशयोर्जगदात्मनोः। न वेदरुद्धधीवृत्तिरात्मानं विश्वमेव च। भगवांस्तदभिज्ञाय गिरिशो योगमायया। आविशत्तद्गुहाकाशं वायुश्छिद्रमिवेश्वरः। आत्मन्यपि शिवं प्राप्तं तडित्पिङ्गजटाधरम्। त्र्यक्षमष्टभुजं शम्भुमुद्यन्तमिव भास्करम्। व्याघ्रचर्माम्बरं शूलधनुरिश्वसि चर्मभिः। अक्षमालाण्डमरुकं कपालं परशुंसः। बिभ्राणं सहसा भान्तं व्यचष्ट हृदि विस्मितः। किमिदं कुत एवेति समाधेर्विरतो मुनिः। नेत्रे उन्मील्य ददृशे सगणं सोमयागतम्। रुद्रं त्रिलोकैकगुरुन्ननाम शिरसा मुनिः। तस्मै सपर्यां व्यदधात् सगणाय सहोमया। स्वागतासनपाद्यार्घ्यगन्धस्रग्धूपदीपकैः। आह चात्मानुभावेन पूर्णकामस्य ते विभो। करवाम किमीशानयेनेदन्निर्वृतं जगत्। नमः शिवाय शान्ताय सत्त्वाय प्रमृडाय च। रजोजुषेऽप्यघोराय नमस्तुभ्यन्तमोजुषे। सूत उवाच एवं स्तुतः स भगवान् महादेवः सतां गतिः।
परितुष्टः प्रसन्नात्मा प्रहसंस्तमभाषत। श्रीमहादेव उवाच वरं वृणीष्व नः कामं वरदेशावयन्त्रयः अमोघं दर्शनं येषां मर्त्यो यद्विन्दते मृतम् ब्राह्मणाः साधवः शान्ता निस्सङ्गा भूतवत्सलाः एकान्तभक्ता अस्मासु निर्वैराः समदर्शनाः सलोका लोकपालास्तान् वन्दन्त्यर्चन्त्युपासते अहञ्च न पृथक् ब्रह्मा स्वयं तु हरिरीश्वरः न ते मय्यच्युते जे च भिदामण्वपि चक्षते नात्मनश्च जनस्यापि तद्युष्मान्वयमीमहि न ह्यं मयानि तीर्थानि न देवा मृच्छिलामयाः ते पुनन्त्युरुकालेन यूयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्यामो येऽस्मद्रूपं त्रयीमयम् बिभ्रत्यात्मसमाधानं तपस्वाध्यायसंयमैः श्रवणाद्दर्शनाद्वापि महापातकिनोऽपि वः शुद्धेरन्नन्त्यजाश्चापि किमु सम्भाषणादिभिः। सूत उवाच इति चन्द्रललामस्य धर्मगुह्योपबृंहितम् वचोऽमृतायनं ऋषिर्नातृप्यत्कर्णयोः पिबन् सचिरं मायया विष्णोर्भ्रामितः कर्षितो भृशम् शिववागमृतध्वस्तक्लेशपुञ्जस्तमब्रवीत्। ऋषिरुवाच अहो ईश्वरचर्येयं दुर्विभाव्या शरीरिणाम् यन्नमन्तीशितव्यानि स्तुवन्ति जगदीश्वराः धर्मं ग्राहयितुं प्रायः प्रवक्तारश्च देहिनाम् आचरन्त्यनुमोदन्ते क्रियमाणं स्तुवन्ति च नैतावता भगवतः स्वमायामयवृत्तिभिः प्रदुष्येतानुभावस्ते मायिनः कुहकैर्यथा सृष्ट्वेदं मनसा विश्वं स्वात्मनानुप्रविश्य यः गुणैः कुर्वद्भिराभाति कर्तेव स्वप्नदृग्यथा तस्मै नमो भगवते त्रिगुणाय गुणात्मने केवलायाद्वितीयाय गुरवे ब्रह्ममूर्तये कं वृणेतः परं भूमन्वरं त्वद्वरदर्शनात् यद्दर्शनात् पूर्णकामः सत्यकामः पुमान् भवेत् वरमेतं वृणेथापि पूर्णकामाभिवर्षणात् भगवत्यच्युतां भक्तिं तत्परेषु तथा त्वयि। सूच उवाच इत्यर्थितोऽभिष्टुतश्च मुनिना सूक्तया गिरा तमाह भगवान् शर्वः शर्वया चाभिवन्दितः कामस्ते महर्षे सत्यो भक्तिमांस्त्वमधोक्षजे आकल्पान्तं यशः पुण्यमजरामरता तथा ज्ञानन्त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तिमत् ब्रह्मवर्चस्विता भूयात् पुराणाचार्यतास्तु ते। सूत उवाच एवं वरान् स मुनये दत्त्वा गात्र्यक्ष ईश्वरः देव्यै तत्कर्म कथयन्ननुभूतं पुरा मुना सोऽप्यवाप्तमहायोगमहिमा भार्गवोत्तमः विचरत्यधुनाप्यद्धाहरावेकान्ततां गतः अनुवर्णितमेतत्ते मार्कण्डेयस्य धीमतः अनुभूतं भगवतो मायावैभवमद्भुतम् एतत् केचिदविद्वांसो मायाप्रसृतिमात्मनः अनाद्यावर्तितन्नॄणां कादाचित्कं प्रचक्षते य एवमेतद्भृगुवर्यवर्णितं रथाङ्गपाणेरनुभावभावितम् संश्रावयेत् संशृणुयादुतो भयोस्तयोर्न कर्माशयसंसृतिर्भवेत्। शौनक उवाच अथेममर्थं पृच्छामो भवन्तं बहुवित्तमम् समस्ततन्त्रराद्धान्ते भवान् भागवततत्त्ववित् तान्त्रिकाः परिचर्यायां केशवस्य श्रियः पतेः अङ्गोपाङ्गायुधाकल्पं कल्पयन्ति यथैव यैः
तान्नो वर्णय भद्रन्ते क्रियायोगं बुभुत्सताम् येन क्रियानैपुणेन मर्त्यो यायादमर्त्यताम्। सूत उवाच नमस्कृत्वा गुरून् वक्ष्ये विभूतिर्वैष्णवीरपि या वेदागमतन्त्राभ्यामाचार्यैः पद्मजादिभिः मायाद्यैर्नवभिस्तत्त्वैः सविकारैरयं विराट् निर्मितो दृश्यते यस्मिन् सचित्के भुवनत्रयम्। एतद्वै पौरुषं रूपं भूः पादौ द्यौः शिरो नभः नाभिः सूर्योक्षिणीनासे वायुः कर्णौ दिशः प्रभोः प्रजापतिः प्रजननमपानो मृत्युरीशितुः तद्बाहवो लोकपाला मनश्चन्द्रो भ्रुवोर्यमः लज्जोत्तरोधरो लोभोद्युतिर्ज्योत्स्ना स्मयो भ्रमः रोमाणि भूरुहा भूम्नो मेघाः पुरुषमूर्धजाः यावानयं स पुरुषो यावत्या संस्थया मितः तावानसावपि महान् पुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्बिभर्त्यजः तत्प्रभाव्यापिनी साक्षाच्छ्रीवत्समुरसा विभुः स्वमायां वनमालाख्यान्नानागुणमयीं दधत् वासश्छन्दोमयं पीतं ब्रह्मसूत्रं त्रिवृत्स्वरम् बिभर्ति साङ्ख्यं योगं च देवो मकरकुण्डले मौलिं पदं पारमेष्ठ्यं सर्वलोकनमस्कृतम् अव्याकृतमनन्ताख्यमासनं यदधिष्ठितम् धर्मज्ञानादिभिर्युक्तं सत्वं पद्ममिहोच्यते ओजस्सहो बलयुतं मुख्यतत्त्वं गदान् दधत् अपान्तत्वं दरवरं तेजस्तत्त्वं सुदर्शनम् नभो निभन्नभस्तत्त्वमसिञ्चर्मतमोमयम् कालरूपं धनुःशार्ङ्गं तथा कर्ममयेषु धी इन्द्रियाणि शरानाहुराकृतिरस्य स्यन्दनम् तन्मात्राण्यस्याभिव्यक्तिरिन्द्रियार्थाः क्रियामताः मण्डलं देवयजनं दीक्षा संस्कार आत्मनः परिचर्या भगवत आत्मनो दुरितक्षयः भगवान् भगशब्दात्मा लीलाकमलमुद्वहन् धर्मं यशश्च भगवान् चामरव्यजने भजत् आतपत्रं तद्वैकुण्ठं निजधामा कुतो भयम् त्रिवृद्वेदः सुपर्णाख्यो यज्ञं वहति पूरुषम् अनपायिनी श्रीः साक्षादात्मभूता हरेः प्रभोः नन्दादयोष्टौ द्वास्थाश्च तेणिमाद्या हरेर्गुणाः वासुदेवः सङ्कर्षणः प्रद्युम्नः पुरुषः स्वयम् अनिरुद्ध इति ब्रह्मन्मूर्तिव्यूहेऽभिधीयते सविश्वतैजसप्राज्ञतुरीय इति वृत्तिभिः अर्थेन्द्रियाशयज्ञानैर्भगवान् भाष्यते ततः अङ्गोपाङ्गायुधाकल्पैर्भगवांस्तच्चतुष्टयम् बिभर्ति स्म चतुमूर्तिर्भगवान् हरिरीश्वरः द्विजवृषभस एष ब्रह्मयोनिः स्वयं दृक् स्वमहिमपरिपूर्णो माययाद्यस्वयैतत् सृजति हरति पातीत्याख्ययानावृताक्षो विसृजत इव निरुक्तस्तत्परैरात्मलभ्यः श्रीकृष्ण कृष्ण सखवृष्णिवृषावनिधृग्राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतारतीर्थश्रवश्रवणमङ्गल पाहि भृत्यान् य इदं कल्य उत्थाय महापुरुषलक्षणम् तच्चित्तः प्रयतो जप्त्वा ब्रह्मवेदगुहाशयम् शौनक उवाच शुको यदाह भगवान् विष्णुराताय पृच्छते सौरे गणो मासि मासि नाना वसति सप्तकः तेषान्नामानि कर्माणि नियुक्तानामधीश्वरैः ब्रूहि नः श्रद्धधानानां व्यूहं सूर्यात्मनो हरेः सूत उवाच आनाद्य विद्यया विष्णोरात्मनः सर्वदेहिनां
निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते। एक एव हि लोकानां सूर्य आत्मादिकृद् हरिः सर्ववेदक्रियामूलं ऋषिभिर्बहुधोदितः। कालो देशः क्रियाकर्ता करणं कार्यमागमः द्रव्यं फलमिति ब्रह्मन्नवधोक्तो जया हरिः। मध्वादिषु द्वादशसु भगवान् कालरूपधृक् लोकतन्त्राय चरति पृथक् द्वादशभिर्गुणैः। धाता कृतस्थली हेतिर्वासुकी रथकृन्मुने पुलस्त्यस्तुम्बुरुरिति मधुमासन्नयन्त्यमी। अर्यमा पुलहाथौजाः प्रहेतिः पुञ्जकस्थली नारदः कच्छनीरश्च नयन्त्येते स्म माधवम्। मित्रोत्रिः पौरुषेयोऽथ तक्षको मेनकाहहाः रथस्वन इति ह्येते शुक्रमासन्नयन्त्यमी। वसिष्ठो वरुणो रम्भा सहजन्यस्तथाहुः शुक्रश्चित्रस्वनश्चैव शुचिमासन्नयन्त्यमी। इन्द्रो विश्वावसुः श्रोता एलापत्रस्तथाङ्गिराः प्रम्लोचा राक्षसस्वर्यो नभोमासन्नयन्त्यमी। विवस्वानुग्रसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्याख्यन्नयन्त्यमी। पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा घृताची गौतमश्चेति तपोमासन्नयन्त्यमी। ऋतुर्वर्चा भरद्वाजः पर्जन्यः सेनजित्तथा विश्व ऐरावतश्चैव तपस्याख्यन्नयन्त्यमी। अथांशुः कश्यपस्तार्क्ष्यो धृतसेनस्तथोर्वशी विद्युच्छङ्कुर्मः शङ्खः सहोमासन्नयन्त्यमी। भगस्फूर्जोरिष्टनेमिरूर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः सहस्याख्यन्नयन्त्यमी। त्वष्टा रुचिकतनयः कम्बलश्च तिलोत्तमा ब्रह्मरातोऽथ शतजिद्धृतराष्ट्र इषम्भराः। विष्णुरश्वतरो रम्भा सूर्यवर्चोऽश्वसत्यकौ विश्वामित्रमुखायेत ऊर्जमासन्नयन्त्यमी। एता भगवतो विष्णोरादित्यस्य विभूतयः स्मरतां सन्ध्ययोर्नॄणां हरन्त्यंहो दिने दिने। द्वादशस्वपि मासेषु देवोऽसौ षड्भिरस्य वै चरन् समन्तात्तनुते परत्रेह च सन्मतिम्। सामर्ग्यजुर्भिस्तल्लिङ्गैर्षयः संस्तुवन्त्यमुम् गन्धर्वाः सम्प्रगायन्ति नृत्यन्त्यप्सरसोऽग्रतः। उन्नह्यन्ति रथं नागाग्रामण्यो रथयोजकाः चोदयन्ति रथं पृष्ठे नैऋता बलशालिनः। वालखिल्याः सहस्राणि षष्टिर्ब्रह्मर्षयो मलाः पुरतोऽभिमुखं यान्ति स्तुवन्तस्तुतिभिर्विभुम्। एवं ह्यनादिनिधनो भगवान् हरिरीश्वरः कल्पे कल्पे स्वमात्मानं व्युह्य लोकान् तपत्यजः। सूत उवाच नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्ये सनातनान्। एतद्वः कथितं विप्रा विष्णोश्चरितमद्भुतम् भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम्। अत्र संकीर्त्यते साक्षात् सर्वपापहरो हरिः नारायणो हृषीकेशो भगवान् सात्वतां पतिः। यत्तद्ब्रह्मपरं गुह्यं जगतः प्रभवाप्ययम् ज्ञानं च सदुपाख्यानं प्रोक्तं विज्ञानसंयुतम्। भक्तियोगश्च व्याख्यातो वैराग्यं च तदाश्रयम् पारीक्षितमुपाख्यानं नारदाख्यानमेव च। प्रायोपवेशो राजर्षेर्विप्रशापात् परीक्षितः शुकस्य ब्रह्मर्षभस्य संवादश्च परीक्षितः। योगधारणयोत्क्रान्तिः संवादो नारदाजयोः अवतारानुगीतं च सर्गः प्राधानिकोऽग्रतः।
विदुरोद्धवसंवादः क्षत्रमैत्रेययोस्ततः पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः ततः प्राकृतिकः सर्गः सप्त वैकृतिकास्तथा ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यतः कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भवः भुव उद्धरणाम्भोधेर्हिरण्याक्षवधो यतः ऊर्ध्वतिर्यगधः सर्गो रुद्रसर्गस्तथैव च अर्धनारी नरस्याथ यथा स्वायम्भुवो मनुः शतरूपा च या स्त्रीणामाद्या प्रकृतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापतेः अवतारो भगवतः कपिलस्य महात्मनः देवहूत्याश्च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनम् ध्रुवस्य चरितं पश्चात्पृथोः प्राचीनबर्हिषः नारदस्य च संवादस्ततः प्रयव्रतं द्विजाः नाभेस्ततोऽनुचरितं वृषभस्य भरतस्य च ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः दक्षजन्मप्रचेतोभ्यस्तत्पुत्रीणां च सन्ततिः यतो देवासुरनरास्तिर्यन्नगखगादयः त्वाष्ट्रस्य जन्मनिधनं पुत्रयोश्च दितेर्द्विजाः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुचरितं गजेन्द्रस्य विमोक्षणम् मन्वन्तरावताराश्च विष्णोर्हयशिरादयः कौर्मं मात्स्यन्नारसिंहं वामनं च जगत्पतेः क्षीरोदमथनं तद्वदमृतार्थं दिवौकसाम् देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंशः सुद्युम्नस्य महात्मनः इलोपाख्यानमत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं शशादाद्या नृपादयः सौकन्यमथशार्यातङ्ककुत्स्थस्य च धीमतः खट्वाङ्गस्य च मान्धातुः सौभरेः सगरस्य च कोसलेन्द्रस्य चरितमद्भुतं किल्बिषापहम् निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निःक्षत्रीकरणं भुवः ऐलस्य सोमवंशस्य ययातेर्नहुषस्य च दौशन्तेर्भरतस्यापि शन्तनोस्तत्सुतस्य च ययातेर्ज्येष्ठपुत्रस्य यदोर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म तस्य वृद्धिश्च गोकुले तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः पूतनासुपयः पानं शकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषस्तथैव बकवत्सयोः धेनुकस्य सह भ्रातुः प्रलम्बस्य च संक्षयः गोपानां च परित्राणं दावाग्नेः परिसर्पतः दमनं कालियस्याहेर्महाहेर्नन्दमोक्षणम् व्रतचर्या च कन्यानां यत्र तुष्टो व्रतैः प्रभुः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनम् गोवर्धनोद्धारणं च शक्रस्य सुरभेरथ यज्ञाभिषेकः कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेर्वधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात्प्रस्थानं रामकृष्णयोः व्रजस्त्रीणां विलापश्च मधुरालोकनं ततः गजमुष्टिकचाणूरकंसादीनां तथा वधः मुतस्यानयनं सूनोः पुनः सान्दीपनेर्गुरोः मधुरायान्निवसता यदुचक्रस्य यत्प्रियम् कृतमुद्धवरामाभ्यां युतेन हरिणा द्विजाः जरासन्धसमानीतसैन्यस्य बहुशो वधः
घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुग्मिण्याहरणं युद्धे प्रमथ्यद्विषतो हरेः हरस्य जृम्भृणं युद्धे बाणस्य भुजकृन्तनम् प्राग्ज्योतिषपतिं हत्वा कन्यानां हरणं च यत् चैद्यपौण्ड्रकसाल्वानां दन्तवक्रस्य दुर्मतेः शम्बरो द्विविधः पीठो मुरः पञ्चजनादयः माहात्म्यञ्च वधस्तेषां वाराणस्याश्च दाहनम् भारावतरणं भूमेर्निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारः स्वकुलस्य च वसुदेवस्य संवादो नारदेन सुरर्षिणा उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्या ह्यखिलाः प्रोक्ता धर्मविनिर्णयाः ततो मर्त्यपरित्याग आत्मयोगानुभावतः युगलक्षणवृत्तिश्च कलौ नृणामुपप्लवः चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षेर्विष्णुदत्तस्य धीमतः शाखाप्रणयनं ऋषेर्मार्कण्डेयस्य सत्कथाः महापुरुषविन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितानीह सर्वशः पतितस्खलितो वार्तः क्षुत्वा वा विवशो ब्रुवन् हरये नम इत्युच्चैर्मुच्यते सर्वपातकात् संकीर्त्यमानो भगवानन्तः श्रुतानुभावो व्यसनं हि पुंसाम् प्रविश्य चित्तं विधुनोत्यशेषं यथा तमोर्को भ्रमिवातिवातः मृषा गिरस्ताह्यसतीरसत्कथा न कथ्यते यद्भगवानधोक्षजः तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयम् तदेव पुण्यं रुचिरन्नवन्नवं तदेव शश्वन्मनसो महोत्सवम् तदेव शोकार्णवशोषणं नृणां यत्रोत्तमश्लोकयशोऽनुगीयते न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं यदि कर्हिचिद्वदेत् तद्ध्वांशतीर्थं न तु हंससेवितं यत्राच्युतस्तत्र हि साधवो मलाः स वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यच्छृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वतभद्रमीश्वरेण चार्पितं कर्म यदप्यकारणम् यशश्रियामेव परिश्रमः परो वर्णाश्रमाचारतपश्रुतादिषु अविस्मृतिश्रीधरपादपद्मयोर्गुणानुवादश्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः क्षिणोत्यभद्राणि शमन्तनोति च सत्त्वस्य शुद्धिं परमां च भक्तिं ज्ञानं च विज्ञानविरागयुक्तम् यूयं द्विजाग्रा बत भूरिभागा यच्छश्वदात्मन्यखिलात्मभूतम् नारायणं देवमदेवमीशमबाह्यभावा भजताधिवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुराणं परमर्षिवक्त्रात् प्रायोपवेशे नृपतेः परीक्षितः सदसृषीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनम् यश्च संश्रावयेन्नित्यं व्यामङ्क्षणमनन्यधीः श्रद्धावान् यश्च शृणुयात् पुनात्यात्मानमेव सः द्वादश्यामेकदश्यां वा शृण्वन्नायुष्यवान् भवेत् पठन्ननश्नन् प्रयतः पूतो भवति पातकी पुष्करे मधुरायां च द्वारवत्यां यतात्मवान् उपोष्य संहितामेतां पठित्वा मुच्यते भयात् देवता मुनयः सिद्धाः पितरो मनवो नृपाः
यच्छन्ति कामान् बहुलान् शृण्वतो येऽत्र कीर्तिताः रुचो यजूंषि सामानि द्विजोऽधीत्यानुविन्दते मधुकुल्याः पयःकुल्या घृतकुल्याश्च तत्फलम् पुराणसंहितामेतामधीत्य प्रयतो द्विजः प्रोक्तं भगवता विष्णोस्तत्पदं परमं व्रजेत् विप्रोधीत्याप्नुयात् प्रज्ञां राजन्यों बुधिमेखलाम् वैश्यो निधिपतित्वञ्च शूद्रः शुद्ध्येत पातकात् कलिमलसंसृतिकालनोऽखिलेशो हरिरितरत्र न गीयते ह्यभीक्ष्णम् इह तु पुनर्भगवानशेषमूर्तिः परिपठितोऽनुपदं कथाप्रसङ्गैः स्वसुखनिभृतचेतास्तद्युदस्तान्यभावोऽप्यजितरुचिरलीलाकृष्टसारस्तदीयम् व्यतनुतकृपया यस्तत्त्वदीपं पुराणं तमखिलवृजिनघ्नं व्याससूनुन्नतोऽस्मि तमहमजमनन्तमात्मतन्त्रं जगदुदयस्थितिसंयमात्मशक्तिम् द्युपतिभिरजशक्रशङ्कराद्यैर्दुरवसितस्तवमच्युतन्नतोऽस्मि उपचितनवशक्तिभिः स्वात्मन्युपरचितस्थिरजङ्गमपालनाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय। सूत उवाच यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। पृष्ठभ्राम्यदमन्दमन्दरगिरिग्रावाग्रकण्डूयनान्निद्रालोः कमठाकृतेर्भगवतः श्वासानिलाः पान्तु वः यत्संस्कारकलानुवर्तनवशाद्वेलानिलेनाम्भसां यातायातमतन्द्रितञ्जलनिधेर्नाद्यापि विश्राम्यति पुराणसङ्ख्यासम्भूतिमस्य वाच्यप्रयोजने दानन्दानस्य माहात्म्यं पाठादेश्च निबोधत ब्राह्मन् दशसहस्राणि पाद्मं पञ्चोनषष्टिकम् श्रीवैष्णवं त्रयोविंशच्चतुर्विंशतिशैवकम् दशाष्टौ श्रीभागवतं नारदं पञ्चविंशतिः मार्कण्डेयं नवाग्नेयं दशपञ्चचतुश्शतम् चतुर्दश भविष्यं स्यात् तथा पञ्चदशानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैव तु चतुर्विंशतिवाराहमेकाशीतिसहस्रकम् स्कान्दं शतं तथा चैकं वामनं दशकीर्तितम् कौर्मं सप्तदशख्यातं मात्स्यं तच्च चतुर्दश एकोनविंशत्सौपर्णं ब्रह्माण्डं द्वादशैव तु एवं पुराणसन्दोहश्चतुर्लक्ष उदाहृतः तत्राष्टादशसाहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थिताय भवभीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यानसंयुतम् हरिलीलाकथाव्रातामृतानन्दितसत्सुरम् सर्ववेदान्तसारं यद्ब्रह्मात्मैकत्वलक्षणम् वस्त्वद्वितीयं तन्निष्ठं कैवल्यैकप्रयोजनम् प्रौष्ठपद्यां पौर्णमास्यां हेमसिंहसमन्वितम् ददाति यो भागवतं स याति परमां गतिम् राजन्ते तावदन्यानि पुराणानि सताङ्गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परम् सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तद्रसामृततृप्तस्य नान्यत्र स्याद्रतिः क्वचित् निम्नगानां यथा गङ्गा देवानामच्युतो यथा वैष्णवानां यथा शम्भुः पुराणानामिदं तथा क्षेत्राणां चैव सर्वेषां यथा काशी ह्यनुत्तमा तथा पुराणव्रातानां श्रीमद्भागवतं द्विजाः
श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंस्यमेकममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारणपरो भक्त्या विमुच्येन्नरः कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपे च नारदाय मुनये कृष्णाय तद्रूपिणे योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतस्तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे य इदं कृपया कस्मै व्याचचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातमुमुचत् भवे भवे यथा भक्तिः पादयोस्तव जायते तथा कुरुष्व योगेशनाथस्त्वं मे यतः प्रभो नामसङ्कीर्तनं यस्य सर्वपापप्राणाशनम् प्रणामो दुःखशमनस्तन्नमामि हरिं परम्